नमस्कारः वीणा श्रूयते हाँ खलु? हाँ श्रूयते श्रूयते। नमस्ते महोदय। नमस्कारः। आरम्भश्लोकं वदतु। वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरु ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानानन्दस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं। सर्वेभ्यः नमस्कारः। अत्र अ, हाँ व्याकरणविषये किञ्चित् अभवत्। एतत् विषये श्रोतव्यमेव। हाँ अत्र स्वागतम्। इदानीम् अत्र रुदादिगणीयः भवती न आगतवती, हाँ परन्तु अत्र गतसप्ताहम् अहं न अ, आगतवती। अत्र छिद् इति अस्ति। हाँ एतत्तु रुदादिगणीयः श्नम् इति विकरणप्रत्ययः अस्ति। हाँ श्नम् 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 इति अस्ति चेत् हाँ अत्र अन्ते मकारः एव श्रूयते। अतः हाँ तत्र मिदुच्चोन्त्यात् परः इति सूत्रं कार्यं करोति। हाँ मिदुच्चोन्त्यात् सूत्रः किम् उक्तं चेत् अत्र अन्तिम अचिवर्णात् परे एव एतत् नकारः आगन्तव्यम् इति। अतः हाँ छिद् इति अस्ति खलु, अत्र इकारः स्वरः एव। हाँ अन्तिमस्वरात् परे अत्र नकारः आयाति, अनन्तरम् अत्र उपविशति मध्ये। अतः एव चिनयोगः ति इति अस्ति। ति हाँ तिप्तस् जि अस्ति खलु, हाँ अत्र हाँ ति आहत्य कार्यं करोति चिनति इति। हाँ आ, तदेव अत्र तृणति इति भवति, भिनति इति भवति, हाँ गुणति इति भवति, अनन्तरं युनक्ति इति भवति। तदेव हाँ इदानीम् अत्र तनादिगणीयधातुः अष्टमगणः गणः धातुः। हाँ अत्र प्रसिद्धम् अत्र किम् अस्ति चेत् अत्र क्रू धातुः अस्ति। सर्वं हाँ वयम् अहं करोमि, सः करोषि, अहं सः करोति, त्वं करोषि, अहं करोमि, तदेव हाँ भवति खलु। प्रसिद्ध हाँ अत्र पदमस्ति करोति इति। अस्तु। अत्र अष्टमगणः पठतु। अष्टमगणः तनादि अष्टमगणः तन् इत्यादयः धातवः तनोति इत्यादीनि क्रियापदानि विकरणप्रत्ययः उ ओ भवति। उदाहरण कृ करोति तृण तृणोति खादति सन् सनोति ददाति। सनोति इत्युक्ते ददाति इति अर्थे आगच्छति। अत्र तृणोति इति खादति किमर्थं चेत् खादति, अनन्तरं कुरु करोति एव भवति। इदानीम् अत्र उकारः ओकारः भवति। केन सूत्रेण? प्रसिद्धसूत्रं जानन्ति एव भवति, आम्, जानाति एव। मन्नाल्नि जानाति वा? किं भगिनि? हा वदतु। किं सूत्रेण अत्र उकारस्य स्थाने ओकारः भवति? सूत्रं भवती अपि गुणमस्ति। जानाति एव। गुणकार्यं भवति। केन सूत्रेण? आद्गुणः। न न न, एतत्तु
धातु विषये भवति अत्र सार्वधातुक अर्धधातुकयोः इत्यनेन सार्वधातुक अर्धधातुकयोः वा? गुणः भवति। इदानीम् अत्र कृ इति धातु पश्येम। कृ इदानीम् अत्र प्रश्नः उदेति। कृ एव धातु अस्ति। अनन्तरम् अत्र चिद् इति रुदादिगणे धातुः चिद् अस्ति। अत्र मध्ये एव नकारः आयाति। अत्र किमपि परिवर्तनं नास्ति एव। परन्तु कृ किमर्थं करोति इति भवति इति प्रश्नः उदेति खलु। इदानीम् अत्र कृ इति अस्ति, ऋकारान्तः अस्ति, करोति किमर्थं भवति इति पश्येम। द्रष्टुं शक्यते वा? शक्यते। इदानीम् अत्र करोति इति अस्ति। अत्र कृ करणे इति अस्ति। कार्यं सर्वदा करणे एव कर्तव्यं खलु। करण, पाणि, पादम्, अनन्तरम् अत्र नेत्रमस्ति, नासिका अस्ति, मुखे अस्ति। एतत् सर्वाणि पदानि कर्णे एव। अतः कार्यं करोति केन इत्युक्ते अत्र करणे एव। इदानीम् अत्र डुक्रोयि इति अस्ति। डु इति प्रथमम् आयाति। केन सूत्रेण एतत् डु इतु भवति? आदिर्निटुडवः। उत्तमम्। आदिर्निटुडवः भवती लिखितवती खलु वीणा? न लिखितवती। आदिर्निटुडवः। एकनिमिषम्, अहं सूचयिष्यामि एतदपि। एतदेव सूत्रं द्रष्टुं शक्यते वा? एतत् आदिर्नुटुडवः। सूत्रसङ्ख्या 135 प्रथमाध्याये तृतीयपादे पञ्चमसूत्रमस्ति आदिर्नुटुडवः। एतत् सूत्रेण उपदेशस्य आदौ विद्यमानः ञि टु तथा दु एते वर्णसमुदायाः इत्संज्ञकाः भवन्ति। अत्र एव इदानीम् अत्र ञि मी दाम् इति अस्ति। ञि मी दाम् इति अस्ति। अत्र पश्यतु, ञि इति अस्ति। आदिर्निटुडवः इत्यनेन एव अत्र ञि इति भवति खलु। द्रष्टुं शक्यते खलु अत्र टु डु। इदानीम् अत्र ञि इति इति भवति। दाम् इति अस्ति। अत्र किं लोपः, कस्य वर्णस्य लोपः भवति अत्र? कोऽपि? अनुनासिक अकारः। आकारः खलु। आकारः अनन्तरम् अनुनासिकवर्णः। अनुनासिकवर्णः अत्र चन्द्रबिन्दु एव अनुनासिकवर्णः। आकार अनुनासिकवर्णः इति भवति। हलन्त्यं तस्य लोपः इति न अत्र उपदेश अज अनुनासिक इत् इत्यनेन उपदेश अवस्थायाम् अस्ति खलु। अत्र उपदेश अवस्थायाम् अनुनासिकवर्णः अस्ति। अतः तत्र उपदेश अवस्थायाम् उपदेश अज अनुनासिक इत् इत्यनेन अत्र इत् भवति। अत्रैव भवति, पश्यतु, मिद् इति अस्ति। ञि इत्यस्य पठतु, भवत्येव वीणा एव पठतु। मिद् नि इत्यस्य आदिर्निटुडवः 135 इति इत्संज्ञा आकारस्य उपदेशे जनुनासिक इत् 132 इति इत्संज्ञा उभयोः अपि तस्य लोपः 139 इति लोपः। मिद् प्लस् नीद्भयः। न एकनिमिषम्। अत्र मिद् इति
कथम् अत्र आदिमवर्णः अन्तिमवर्णः कथं लोपम् इति वयं दृष्टवन्तः। हा इदानीम् अत्र धातुपाठे किम् अस्ति इति पश्यामि। धातुपाठे करोति इति अस्ति खलु। हा इदानीम् अत्र मृणालिनी पठतु। ऋकरणे ऋकृय् द्वादयो धातवः प्रथमाध्याये तृतीयपादे प्रथमं सूत्रं ऋयोग लट् वर्तमाने लट् अनन्तरं ऋयोग तिप् तिप् तस् झि क्षम्यतां तिप् तस् झि सिप् थस् थ मिप् वस्मस् ता आतां झाम् अग्रे अस्ति वा ता आतां झ ता आतां झ ता न दृश्यते आतां द्वम् ता आतां झ था सा थ था सा ध्वां ध्वम् इड् वहिं महिम् अनन्तरं कृ योग मृणालिनी वीणा भगिनी एतत् मनसि स्थापनीयमेव। कण्ठस्थीकरणं करणीयमेव। अस्तु तिप् अस्ति बहु मुख्यकार्यम् अत्र अस्ति। कण्ठस्थीकरणं सुलभतया आयाति चेत् अत्र तिप् तस् जि इति बृहत् सूत्रेण इति वक्तुं शक्यते एव। प्रथमम् एतत् कण्ठस्थीकरणम् अनन्तरमेव तिप् दस् जि इति बृहत् सूत्रेण अत्र तिप् इति विवक्षा। तिप् इति विवक्षा कुत्र भवति? प्रथमपुरुष एकवचने। अतः तत्र तिप् इति आयाति। इदानीम् एतत्तु कृ धातुः कुत्र भवति? तनादिगणे भवति। अतः प्रसिद्धसूत्रमस्ति तनादि कृभ्यः उः इति। एतत् सूत्रं किं बाधित्वा आयाति तत् स्थाने? मया बहुवारम् उक्तं किं बाधित्वा तनादि कृभ्यः उः इति आयाति? उत्तमं। कर्तरि शप् बाधित्वा एव तनादि कृभ्यः उः। अतः तत्र तत् सूत्रेण कृ इति अस्ति खलु। अत्र कृ ऋकारः अस्ति। अत्र ऋकारस्य स्थाने सार्वधातुक अर्धधातुकयोः इत्यनेन कर् भवति। कर् इदानीम् अत्र तनादिकृभ्यः उः एतत् विकरणप्रत्ययम् अस्ति। अत्र उ इत्युक्ते किम्? विकरणप्रत्ययः। विकरणप्रत्ययम् एतत् मध्ये आयाति। इदानीम् अत्र कर् इति अस्ति, उ इति अस्ति। उ पुनरपि सार्वधातुक अर्धधातुकयोः इति गुणकार्यं कृत्वा उकारस्य स्थाने किं भवति? ओकारः भवति। इदानीं कर् योगः ओ योगः ति इति भवति। करोति अन्तिमरूपं निष्पन्नं। करोति सः करोति, त्वं करोषि, अहं करोमि इति भवति। अत्र किञ्चित् कालानन्तरम् एतत् कुत्र कुत्र कुरुतः कुर्वन्ति, कुरुतः कुरुत, करोमि, कुर्वः कुर्मः। किञ्चित् कालानन्तरं बहवः सूत्राणि मिलित्वा एव अत्र कार्यं भवति। किञ्चित् कालानन्तरं पश्यामः। इदानीं भवन्तः शिशवः इव अस्ति, शिशवः इति सन्ति। अतः किञ्चित् कालानन्तरं वयं पश्यामः। इदानीम् अग्रे पठतु। वीणा भगिनी पठतु। क्रियादिगणे क्रियादिगण नवमः गणः क्री इत्यादयः धातवः क्रीणाति इत्यादीनि क्रियापदानि। विकरणप्रत्ययः श्ना न भवति। उदाहरण ग्रह गृह्णाति, ज्ञा जानाति, अश् अश्नाति, अश्नाति अर्थ खादति, वृ वृणाति, बन्ध बध्नाति। मृणालिनी वदतु, श्ना इति अस्ति खलु। श्ना इति किम् अस्ति अत्र? श्ना इति विकरणप्रत्ययः एव खलु। किम्? विकरणप्रत्ययः श्ना। उत्तमं, विकरणप्रत्ययः। अत्र न एव तिष्ठति, श् इति अस्ति खलु। श् एतत् केन सूत्रेण इति भवति? सर्वे जानन्ति एव।
वीणा वदतु। लशक्वतद्धिते। उत्तमं मृणालिनी। हा, लशक्वतद्धिते इत्यनेनैव शकारस्य लोपः भवति। अत्र हम्म। गृह् इति अस्ति, परन्तु ग्रह् इति क्याच् अस्ति खलु, हा, ग्रह् हा, ग्रह्, परन्तु अत्र रेपः अस्ति ग्रह् इति, परन्तु हा, गृह्णाति इति भवति। हाँ। रेपस्य गृह्णाति। स्थाने हा, ऋकारः गृह् आदेशः हा, भवति। एतत् कथं भवति इति वयं पश्येम धातुरूपेण। अत्र एतत् ग्रह् भुवादिधातवः अस्ति, वर्तमाने लट् अस्ति, तिप्तस् जी भवति। अत्र क्रयादिभ्यः श्ना इति भवति। वीणा इदानीं वदतु, हा, क्रयादिभ्यः श्ना हा। किं बाधित्वा एतत् सूत्रम् आयाति अत्र? इदानीमेव किम्? मृणालिनी भगिनी उक्तवती। लशक् लशक्वत् इति मृणालिनी वदतु। कर्तरि शप्। कर्तरि शप्। अस्तु। कर्तरि शप् बाधित्वा एव हा, हा, अत्र क्रियादिभ्यः श्ना इति भवति। इदानीम् अत्र एतत् बृहत् सूत्रमस्ति। ग्रहीजा वयि व्यदि वष्टि विचति वृच्छति पृच्छति वृजतीनां निति च इति बृहत् सूत्रमस्ति। एतत् सूत्रेण अत्र ग्रहस्थाने रेपस्य स्थाने ऋकारः भवति। एतत् बृहत् सूत्रमस्ति। अस्तु। हा, एतत् ग्रही ज्या इति एकं धातु अस्ति। वयि व्यदि वष्टि विचति वृच्छति पृच्छति वृज्यतीनाम् इति बहवः धातवः अत्र सन्ति। इदानीम् अत्र गणितम् इत्युक्ते किम्? गणयति इत्युक्ते किम्? कौण्ट्। गणयति, कौण्टिङ्ग्, उत्तमं, हा, कौण्ट्। कौण्टिङ्ग् अस्ति। हा, इदानीम् अत्र बहवः धातवः अत्र सन्ति बृहत् सूत्रेण। इदानीमेव मया उक्तम्। अतः किं वक्तव्यं चेत् परिगणितधातवः, परिगणितधातवः, बहवः धातु सन्ति खलु अत्र, हा, हा, अतः परिगणितधातु इति वक्तव्यं। कुत्रापि लिखतु, बहवः धातुः एकस्मिन् सूत्रे आयाति चेत् तत् स्थाने किं वक्तव्यं चेत् परिगणितधातवः। इदानीम् एतत् धातुना एव अत्र गुरु इति भवति। भगिनी निति च इत्यनेन किं बाधितम् अत्र? गुणं निति बाधितम्। च गुणनिषेधः भवति। आम्। यत्र यत्र मया पूर्वम् उक्तं स्थूलाक्षरैः मया सूचितमेव। स्थूलाक्षरैः यत्र भवति तत् स्थाने किं भवति? गुणकार्यं भवति इति, गुणकार्यं भवति इति उक्तम्। एतत् सूत्रं पश्येम इदानीम् अत्र ग्रह उपादाने ज्या, अत्र बहवः धातवः सन्ति। इदानीम् अत्र इत्येषां धातूनां निति प्रत्यये परतः चकारात् किति च सम्प्रसारणं भवति। इदानीम् अत्र सम्प्रसारणम् इत्युक्ते किम्? कित् नित् अस्ति चेत् अत्र एतत् सूत्रेण, बृहत् सूत्रेण अत्र सम्प्रसारणम् इति भवति। सम्प्रसारणम् इत्युक्ते किं न जानन्ति। इको एनचि इति सूत्रं जानन्ति वा? आम्। इको एनचि, इदानीं पश्यतु, इको एनचि मध्ये क्रमेण अत्र भवति। इकस्थाने आदेशः भवति अचि परे। आम्, इको एनचि अस्ति। अत्र इक् स्थाने किम् आदेशः भवति? यनादेशः भवति। यनादेशः
इदानीम् इ अस्ति खलु वीणा हा अत्र या आयाति आय अस्तु हा उ अस्ति चेत् हा व व आयाति हा ऋ अस्ति चेत् रेपः आयाति हा लु अस्ति ऋ चेत् ऋ अस्ति चेत् लकारः ल हा आयाति एतत् इकः स्थाने यनादेशः कुत्र भवति चेत् अच्वर्णः परे अस्ति चेत् एव एतत् परिवर्तनं भवति इदानीम् अत्र उदाहरणरूपेण पश्यतु दधि इति अस्ति दधि इति पदमस्ति अन्तिमवर्णः किम् इकार उत्तमम् हा इदानीम् अत्र इति अस्ति अत्र हा कुत्र भवति अचिवर्णे अच् भवति हा इदानीम् एतत् दृष्ट्वा इको एनर्जि सूत्रं किं कार्यं करोति ई स्थाने य या आदेशः भवति आगच्छति हा अतः एव इ इति स्थाने या भवति हा इदानीं सम्प्रसारणम् इत्युक्ते किं भवति चेत् तद् उल्टा भवति सम्प्रसारणस्थाने या स्थाने इ भवति वा स्थाने उ भवति रेपस्थाने ऋ रेफस् भवति उल्टा भवति एतत् हा अतः एव रेपस्य स्थाने ग्रह इति अस्ति हा परन्तु अत्र उल्टा इति भवति अतः हा रेपस्य स्थाने इदानीं किं भवति ऋ उत्तमम् हा उपरि अस्ति खलु हा उपरि अस्ति रेपस्थाने ऋ आगत्य कार्यं करोति हा अतः एव सम्प्रसारणम् इति भवति हा कुत्र तद् गृह किं कृतवन्तः अत्र गृह इति गृह्णाति इति रूपं पश्येम किं किं गृह्णाति गृह धातु खलु गृह हा कथम् आगतम् इदानीम् अत्र गृही जा वयि व्यधि वचि वष्टि विचति वृच्छति पृच्छति वृजतीनां निति च नित् अस्ति चेत् अत्र नित् अस्ति चेत् किति भवति सम्प्रसारणं भवति अतः एव सम्प्रसारणम् इत्युक्ते उल्टा भवति या स्थाने हा इ आगच्छति इदानीम् अत्र पश्यतु गृह अस्ति न इति भवति इदानीम् अत्र अकारः आयाति मध्ये हा सम्प्रसारणम् इत्युक्ते गृह भवति हिक् मध्ये एकनिमिषं 6116 अस्ति किति परच चकारात् किति च सम्प्रसारणं भवति ग्रह गृहीतः इति भवति अनन्तरं तदेव भवति इदानीम् अत्र इति सम्प्रसारणः दीर्घः कृते एतत् अत्र नास्ति लिवादिभ्यः नास्ति ज्याजीनः यकारस्य स्थाने ईकारः भवति इदानीम् अत्र ग्रह इति अस्ति खलु ग्रह ग्र अह्येव भवति खलु ग्र अह्येव इदानीम् अत्र बृहत् सूत्रेण ग्रहीन् स्थाने गृह भवति इदानीं गृह अह भवति सम्प्रसारणं भवति
अत्र किमपि सम्प्रसारणाच इति भवति। एतत् सूत्रं तु अन्यसूत्रमस्ति 6107। एकनिमिषम्। रेपस्य स्थाने ऋकारागमनम् अस्ति तर्हि तत्र अकारः आवश्यकः खलु? साक्षात् रेप ऋकारः भवति 6108 अस्ति। एकनिमिषम्। 108 सम्प्रसारणानि। एतत् पठतु, मृणालिनी पठतु। सम्प्रसारणं सम्यकात् सम्प्रसारण सम्यकात् वर्णात् अच् वर्णे परे पूर्वपरयोः एकः पूर्वरूप एकादेशः भवति। अच् वर्णे परे पूर्वपरयोः एकः पूर्वरूपम् एकादेशः भवति। पूर्वरूपमेव अत्र एकादेशः भवति। सम्प्रसारणाच अतः तत्र पूर्वरूपमेव, अतः अत्र पूर्वरूपं गृह् एव तिष्ठति। अत्र न इति अस्ति। इदानीम् अत्र न इति क्रियादिभ्यः श्ना इत्यनेन एव न भवति। इदानीम् अट्टुकुपवाङ्नुं व्ययवायेपि इत्यनेन दन्त्ये नकारस्य स्थाने मूर्धन्य नकारः। मृणालिनी, एतत्तु मया उक्तमेव। अस्माकं कृते आचार्यः अपि सः एतदेव उक्तवान्। दन्त्ये नकारस्य स्थाने मूर्धन्य नकारः। अतः तत्र अट्टुकुपवाङ्नुं व्ययवायेपि इति सूत्रेण एव अत्र न आगच्छति, न इति अस्ति। अतः गृह्णाति। अहं गन्तुकं गृह्णामि, कैच इति अर्थे आगच्छति खलु। अत्र उपादाने इति अस्ति। उपादाने इत्युक्ते गृहधातोः अर्थं किमस्ति? उपादाने। अपादाने इत्युक्ते पञ्चमी। उपादाने अर्थात् स्वीकारः खलु, स्वीकरणीयम्। उपादाने इत्युक्ते पश्येम। दानम् इति अस्ति। उप इत्युक्ते समीपवर्तिनः इति अर्थे एव आयाति। अत्र पश्येम। चतुर्थी कृते वयं किं वदामः? उपादाने खलु, उपादाने चतुर्थी एव खलु। उपादाने दाने इत्यर्थे आयाति चेत् अत्र चतुर्थी एव। अपादाने पञ्चमी खलु। अपादाने पञ्चमी। सम्प्रदाने चतुर्थी। सम्प्रदाने चतुर्थी वा? उपादाने उपादानम् इत्युक्ते अक्सेप्टेन्स् इति अस्ति। उपादानम् उप आङ् पूर्वकः धातुः ल्युडन्तमस्ति। टेकिङ्ग्, रिसीविङ्ग् दान अर्थे एव अस्ति। उपादानम् इत्युक्ते लेन देन के लिए इति अस्ति खलु हिन्दी भाषायाम्। उपादानम् इत्युक्ते रिसीविङ्ग् अण्ड् आल्सो टेकिङ्ग् अपि अस्ति। स्वीकरणीय। भगिनि, उप इति उपसर्गेण विपरीतार्थं प्राप्तं खलु। दानं तु न एकनिमिषम्। अत्र उपसर्गरूपेण यत्र धातोः विषये स्वीकुर्मः चेत्
अत्र अन्यत्र नीयते इति अर्थमस्ति, परन्तु जयति इति अस्ति। अत्र वियोजनेन विजयते इति परस्मैपदिनः रूपम् आत्मनेपदिनः अभवत्, परन्तु अर्थं समानमेव। अर्थं समानं। किञ्चित् समये अर्थं विपरीतमस्ति, किञ्चित् स्थाने अर्थं समानमेव। इदानीम् अत्र दानमिति इत्युक्ते वि आर् जस्ट् गिविङ्ग् आगमसर्गः अस्ति खलु तत्र, गच्छति आगच्छति विरुद्धं। विपरीतार्थम् अत्र। इदानीम् अत्र उपादानम् इत्युक्ते, दानम् इत्युक्ते we are just giving Giving. somebody, Ah. receiving also, and at the same time it's upadanam is it's coming as taking also upadanam. अत्र किमपि taking also receiving also विपरीतार्थमेव अत्रापि। अस्तु, उपसर्गयोजनेन। भगिनी तत्र गृह्णाति इति पद यदा वयं दृष्टवन्तः, तत्र नीति च इति भागस्य अर्थं न अवगतम्। अत्र नित् प्रबाद्य एव अत्र सम्प्रसारणम् आयाति। नित् प्रबाद्य वा अत्र? नित् प्रबाद्य। नीति च, नित् इत्युक्ते किम्? यत्र यत्र स्थूलाक्षरैः मया सूचितमेव, अहं पुनरपि सूचयिष्यामि। ग्रूप् मध्ये मया प्रेषितमेव, दृष्टवन्तः वा? परन्तु नित् किमस्ति तत्र? निति सप्तमी अस्ति खलु? निति नीति सप्तमी अस्ति। अत्र पश्यतु, इदानीं स्थूलाक्षरैः द्रष्टुं शक्यते खलु? अत्र यत्र यत्र स्थूलाक्षरैः आयाति तत्र तत्र गुणकार्यं भवति इति, परन्तु तः अन्ति इति अस्ति, तः ता इति अस्ति, वः मः अस्ति, अत्र स्थूलाक्षरैः नास्ति। तत् स्थाने एतत् हलन्त वर्णः अनन्तरम् अपित् अस्ति। स्थूलाक्षरैः किम् अस्ति चेत् पित् अस्ति। यत्र यत्र पित् अस्ति तत्र गुणकार्यं भवितुम् अर्हति, गुणकार्यं भवितुम् अर्हति न भवति एव। इदानीम् अत्र तः अस्ति, अत्र हलादि अपित् अस्ति। यत्र यत्र अपित् अस्ति अत्र गुणनिषेधः भवति। केन सूत्रेण? अत्र निति आरोपितं भवति। निति आरोपितं भवति चेत् अत्र निति च इति एतत् सूत्रमस्ति, तत् सूत्रेण अत्र गुणनिषेधः भवति। अतः एव तत् सूत्रेण एव अत्र इदानीं तर्हि अत्र कस्य बाधितम्? अत्र अस्मिन् नाम अत्र ग्रहयोगश्ना योगति, अत्र कस्य गुणं बाधितम् अत्र? आम्, अत्र ग्रहीजा वै व्यदि इति सूत्रेण एव अत्र ग्रहस्थाने गृह् भवति, मनसि स्थापनीयम्। अनन्तरम् अत्र शीङ् इति एक धातु अस्ति, शीङ्। अत्र अपि शीङ् इति धातु अस्ति। अत्र एतत् अत्र विशेषणरूपेण एकः सूत्रम् आयाति, शीङ्गः सार्वधातुके गुणः इत्यनेन एव अत्र गुणः भवति। सार्वधातुक आर्धधातुकयोः इत्यनेन नास्ति। सूत्रं 4000 अस्ति खलु, 4000 सूत्राणि सन्ति। अत्र पाणिनिना सूत्रं कुत्रापि न व्यर्थं भवेत्, अतः बहवः सूत्राणि सन्ति। सर्वदा सार्वधातुक आर्धधातुकयोः पुगन्तलघुपदस्य च इत्यनेन एव गुणकार्यं भवितुं न अर्हति। एतत् शेते इति अस्ति, शी इति अस्ति, अत्र
पूर्णतया द्रष्टुं शक्यते चेत् वयं किं वक्तुं शक्यते शी इति अस्ति अतः इकारः दीर्घ इकारः अस्ति सार्वधातुक अर्धधातुकयोः इत्यनेन इकारस्य स्थाने एकारः भवति इति वक्तुं शक्यते खलु परन्तु अत्र न भवति बृहत् सूत्रमस्ति विशेषसूत्रमस्ति शिङ्गः सार्वधातुको इत्यनेन एव गुणः भवति वन्नालि समीचीनं वा आमामां शिङ् सार्वधातुक इदानीम् अत्र ग्रहीजा व्यधि व्यति एतत् सूत्रेण एव अत्र कार्यं भवति अतः तत्र ग्रह् भवति ग्रहस्थाने गृह् भवति अनन्तरं सम्प्रसारणच इत्यनेन पूर्वपरयोः पररूपम् आदेशः भवति अत्र अकारः तिष्ठति अः एव तिष्ठति अत्र पूर्वपरयोः अकारः एव तिष्ठति अतः तत्र गृह् योगः न योगः ति अटकुपु वाङ्नुं व्ययवायेपि इत्यनेन दन्ते नकारस्य स्थाने मूर्धने नकारः आयाति अतः गृह्णाति इति अन्तिमरूपं निष्पन्नम् समीचीनं प्रश्नः उदेति वा प्रश्नः उदेति वा संशयः अस्ति वा इदानीम् अत्र मृणालिनी पठतु दशमगणः चुरादिः दशमः गणः चुर् इत्यादयः धातवः चोरयति इत्यादीनि क्रियापदानि स्वार्थे निच् प्रत्ययः तदा विकर्ण प्रत्ययः शप् अतः आहत्य अय उदाहरणं क्षल् क्षालयति प्रेषयति कथ् कथयति गण गणयति चिन्तयति भक्ष भक्षयति इदानीम् अत्र क्षल् धातुः पश्येम एतत् चुरादिगणः अत्र प्रसिद्धसूत्रम् अत्रापि भवति अत्र भवती पठतु वन्नालिनी भगिनी पठतु आम् क्षल् शौचकर्मणि क्षण शौचम् इत्युक्ते किं शुद्धं खलु शुद्धीकरणीयं तर्हि क्षल भुवादयो धातवः क्षल् निच् योगनिच् अत्र अहं पठामि वा अत्र एकनिमिषं 3125 अस्ति खलु अत्र एतत् पठतु सत्याप पाश रूप वीणा स्थूल श्लोक सेना लोम त्वच वर्म वर्ण चूर्ण चुरादिभ्यः पंचमी बहुवचनं निच् प्रथमा एकवचनं इदानीम् उपरि पठतु तिष्ठः सत्याप पाश रूप वीणा तुल श्लोक सेना लोमत्वच् वर्म वर्ण चूर्ण चुरादिभ्यो निच् एतत् इदानीं किं वक्तुं शक्यते बहवः धातवः सन्ति मया लेखनार्थम् उक्तवती खलु किम् अत्र अस्ति परिगणितधातवः खलु यत्र यत्र एतानि धातूनि आयाति धातवः आयाति तत् स्थाने निच् इति आयाति कार्यं करोति निच् मध्ये निच् इति अस्ति निच् मध्ये ई एव तिष्ठति अत्र ई नि केन सूत्रेण इत् भवति नकारः आदिर्नुटुडवः न न न न चुटु इत्यनेन चुटु इत्यनेन
चुटु इत्यनेन अत्र वीणा भगिनी पठतु। प्रत्ययस्य औपदेशिकस्वरूपस्य आदौ विद्यमानः चवर्गीयवर्णः टवर्गीयवर्णः च इत्यसंज्ञकः भवति। इत् संज्ञकः भवति। अत्र आ, इत्- चावर्गः आ, चावर्गः कति वर्णाः सन्ति? 5 टावर्गः 5 वर्णाः सन्ति। एतत् कुत्र तिष्ठति? प्रत्ययस्य औपदेशिकस्वरूपस्य आदौ विद्यमानः इदानीं नकारः तिष्ठति खलु अत्र आदौ विद्यमानः नकारः इत्तु भवति। केन सूत्रेण? चुटु चुटु इति सूत्रेण। इदानीम् अत्र चकारः केन सूत्रेण इत्तु भवति? हलन्त्यम् हलन्त्यम् इत्यनेन इत्तु भवति। तस्य लोपः इत्यनेन लोपः अपि भवति। इदानीम् अत्र किं तिष्ठति? चाल् योग इ इदानीम् अत्र किं तिष्ठति? इ अनुबन्धलोपानन्तरं इ इ एव तिष्ठति तदेव। इदानीं चल् योगः इ भवति। इदानीम् एकं सूत्रम् आयाति। अत उपदा वर्णस्य विषये दीर्घः भवति इति अत उपदायाः इति सूत्रं वदति। उपदा इत्युक्ते किम्? उपान्तिमवर्णः अन्तिमवर्णस्य पूर्ववर्णः। अन्तिमवर्णस्य पूर्ववर्णः। अतः उपदायाः इत्यनेन वृद्धिः भवति। वृद्धिः भवति इत्युक्ते दीर्घः भवति। अत्र छ इति अस्ति, छ एव इदानीं दीर्घः भवति। अतः किं भवति? शाल् इति भवति। शाल् इदानीम् इ भवति। इदानीम् एतदपि वर्तमाने लट् भवति। तिप् इति विवक्षा अस्ति, अतः तत्र चिप् योजनेन चाल् योगः ति योगः तिप् भवति। इदानीम् एतत्तु भुवादिगणीयधातवः, अतः तत्र किं इदानीम् एकनिमिषम्। इदानीं तिप् अनन्तरं पश्येम। नूतनधातुः इदानीं भवति। किं? शाल् योगः इ योजनेन किं भवति? चाली इति नूतनधातुः आयाति। अनन्तरमेव कार्यं भवति। किं कार्यं? चाल् योगः इ अस्ति, एतत्तु भुवादेयधातवः, अतः शप् कर्तरि शप् इत्यनेन शप् आयाति। शकारः केन सूत्रेण इति भवति? लशक्वतद्धिते। अत्र शकार उत्तरवर्ति किं तिष्ठति? अकारः। तत् अकारः एव इदानीम् अस्ति अत्र। पकारः अलन्त्यं तस्य लोपः इत्यनेन इति भवति। इदानीं शाल् इति भवति, इ अपि अस्ति। एतत्तु कर्तरि शप्, अतः किं भवति? सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः भवति। अतः इकारस्य स्थाने किं भवति? एकारः भवति। इकारस्य स्थाने एकारः भवति। एतत् एकारः तदैव न तिष्ठति। एकारस्य स्थाने एचो यवा यावः इति सूत्रम् आयाति। एचो यवा यावः सूत्रं मया पूर्वमेव सूचितम्। ए ऐ ओ औ इति अस्ति खलु वीणा भगिनी? ए ऐ ओ औ ए स्थाने किम्? एकनिमिषम्। 6178 एचो यवा यावः क्रमेण अत्र क्रमेण ऐ अव् ऐ आव् इति आदेशः भवन्ति। एकनिमिषम्।
भगिनी वीणा भगिनी हाँ मृणालिनी कः विषयः प्रचलन् अस्ति वर्गे हाँ वर्गे कः विषयः प्रचलन् अस्ति इदानीं एकनिमिषं हाँ कोरियर् आगच्छति एकनिमिषम् अस्तु अस्तु किं मृणालिनी न इदानीम् अभ्यासे हिमा भगिनी भगिन्याः वर्गे हाँ इदानीं किं प्रचलति अभ्यासः विषयः कः I didn't understand the second part. What did you say? अस्तु इदानीं पश्यतु अत्र क्रमेण एतत् आयाति ए स्थाने ओ स्थाने ऐ स्थाने औ स्थाने ए स्थाने किम् अस्ति अयादेशः औ स्थाने किम् आयाति अवादेशः ऐ स्थाने किं भवति ऐ स्थाने आयादेशः औ स्थाने आवादेशः एतत् कुत्र भवति अच् वर्णे परे अस्ति चेत् अच् वर्णः परे अस्ति चेत् इदानीं क्रमेण अत्र पश्येम एचो एव यावः भवति इदानीम् ए स्थाने किं भवति अयादेशः भवति अतः चाल् योगः ऐ योगः आयोगः ति वर्णमेलनेन किं भवति अत्र चालयति इति भवति अन्तिमरूपं चालयति इति भवति एतत् निचरूपं निजन्तं पाठयामि चालयामि गायामि तदेव प्रथमम् अत्र एतत् पर्यन्तं चालि इति एव नूतन धातुः निचरूपेण अनन्तरम् अत्र सार्वधातुकः साधारणतया आयाति कर्तरि शप् एतत् योजनेन चालयति इति अन्तिमरूपं निष्पन्नम् अस्तु एतदेव चुरादिगणविषये वयं दृष्टवन्तः इदानीम् अत्र दशमगणः अभवत् एव अत्र मया प्रेषितं एएस्के मध्ये भवन्तः समीपे अस्ति वा इति अहं न जानामि भवन्तः समीपे अस्ति वा किम् अस्ति चेत् एतत् पठतु वीणा भगिनी पठतु पठितुं शक्यते खलु संज्ञासूत्रं येन नामकरणं क्रियते सुप्तिकन्तं पदम् 1-4 एकनिमिषम् अत्र न सम्यक्तया श्रूयते अहं प्रथमं लीव् करोमि अनन्तरम् आगमिष्यामि एकनिमिषम् इदानीं पठतु संज्ञासूत्रं येन नामकरणं क्रियते सुप्तिगन्तं पदं 1-4-14 परिभाषासूत्रं यत्र नियमः नास्ति एकनिमिषम्
संज्ञासूत्रम् अस्ति। हा यत्र संज्ञा इत्युक्ते किम्? नौन् अत्रैव उत्तरमस्ति खलु, नाम। नाम हा नाम नामकरणं क्रियते, अनन्तरं तत् स्थाने आदेशः आगमः अपि भवति। हा आदेशः आगमः अपि भवति। हा अनन्तरं अग्रे पठतु। परिभाषासूत्रं यत्र नियमः नास्ति एतादृशं सूत्रम् आगत्य नियमयति नियमयति स्थानेनन्तरमः स्थानेन्तरतमः। स्थानेनन्तरमः स्थानेन्तरतमः इत्युक्ते इदानीम् एचो एव यावः दृष्टवन्तः खलु? श्रूयते खलु? हा इदानीम् एचो एव यावः दृष्टवन्तः खलु? तत्र ए स्थाने ऐ, अनन्तरम् आ स्थाने औ, ऐ स्थाने आय्, ओ स्थाने औ स्थाने आव् इति भवति। एतत् क्रमेण भवति। एतत् स्थानेन्तरं तमः। स्थानं यत्र अस्ति अत्र अन्तरतमः, एतत् तत् स्थाने क्रमेण आगच्छति इति परिभाषासूत्रं। नियमः सूचयति यत्र किं कार्यं भवितव्यम् इति अत्र नियमः सूचयति। एतदेव परिभाषासूत्रम्। इदानीम् अत्र विधिसूत्रम् अस्ति, पठतु। विधिसूत्रं येन कार्यं विधीयते इको एणचि। कार्यं यत्र विधीयते इको एणचि, इकः स्थाने यनादेशः इति भवितव्यम् इति भवनीयम् इति विधिसूत्रं भवति। इदानीम् अग्रे मृण्मल्ली पठतु। आम्, नियमसूत्रं येन पूर्वात् विद्यमानः नियमः सीमितो भवेत्। रात्सस्य सूत्रम्। रात्सस्य इत्यनेन सकारस्य लोपः भवति। इदानीम् अत्र नियमं सूचयति। पूर्वात्, येन पूर्वात् विद्यमानः नियमम् अत्र अस्ति एव। अत्र सीमितः, सीमा इत्युक्ते किम्? लिमिट्, बौण्ड्री। उत्तमं, लिमिट् एव। अत्र सीमा सूचयति नियमसूत्रम्। एतदेव अत्र नियमः भवति, तद् अनुसृत्य एव कार्यं करणीयम् इत्यादि नियमसूत्रम्। अग्रे पठतु मृण्मल्ली। रात्सस्य किं करोति? सकारस्य लोपः भवति। अग्रे पश्येम। अतिदेशसूत्रं येन कस्यचित् शब्दस्वरूपस्य स्वभावः परिवर्तेत। सार्वत्रिकम् अपित्। प्रथमाध्याये द्वितीयपादे चतुर्थं सूत्रम् इति सूत्रेण यः नित् नास्ति स नित्वत् स्यात्। इदानीं भवत्याः प्रश्नः उदेति खलु, अत्र निति इत्युक्ते किम्? प्रश्नः उदेति खलु। गृहीजा वयव्यदि वयवच्छि विच्छति विच्छति इति बृहत्सूत्राणां बृजादीनां निति च इति सूत्रम् आयाति खलु। तत् स्थाने निति इति अस्ति। अतिदेशसूत्रं येन कस्यचित् शब्दस्वरूपस्य स्वभावः परिवर्तत। अत्र स्वभावः अपि परिवर्तत। एतत् अतिदेशसूत्रं मया पूर्वमेव उक्तम्। अत्र यत्र नित् नास्ति अत्र नित् आरोपितं भवति। इदानीं तीतः अन्ते अस्ति, ती गुणकार्ये भवति, तः इति अपित् अस्ति, हलन्त्यम् अपित् अस्ति। अत्र नित्वत् इति आरोपितं भवति। अतः नित्वत् आरोपितं भवति चेत् किञ्चित् इति सूत्रेण अत्र गुणनिषेधः भवति। एतत् अत्र निद्वत् स्यात्। नित् नास्ति, परन्तु नित्वत् अत्र वत् इत्युक्ते किम्? इव, नित्वत् इव कार्यं भवति, अत्र आरोपितं भवति इति वक्तुं शक्यते। अग्रे पठतु। अधिकारसूत्रं यस्य अनुवृत्तिः भवति बहुषु सूत्रेषु संहितायां षष्ठमाध्याये। इदानीं नच्च पदान्तस्य जलि इति सूत्रं स्वीकुर्मः चेत् अनुस्वारस्य यै परसवर्णः इति सूत्रं क्रमेण आयाति। अनुस्वारः अस्ति,
अनन्तरम् अत्र परसवर्णः कार्यं करोति। किञ्चित् सूत्रम् अनुवृत्तिसहितसूत्रेण एव कार्यं भवति। किञ्चित् सूत्रमेव सूत्रं स्वयं सम्पूर्णम् इति आयाति, परन्तु प्रायः अनुवृत्तिसहितसूत्रेण एव कार्यं भवति। अत्र सुप्तिगन्तं पदम्, अनन्तरं स्थानेन्तरतमः, अनन्तरम् इको एनचि इति अस्ति, रात्सस्य, अनन्तरम् सार्वधातुकम् अपित्, अत्रैव उत्तरम् अस्ति। सार्वधातुकम् अपित्, अपित् इत्युक्ते किम्? पित् नास्ति इति। पित् नास्ति, अतः किं कार्यं? नित्वत्। नित्वत् भवति। किं कार्यम् अत्र? गुणकार्यं। निषेधः, गुणनिषेधः भवति खलु। निषेधः कुत्र भवति? गुणे। न, निषेधः कुत्र भवति? यत्र प्रवृत्तिः भवति तत् स्थाने एव निषेधः भवति खलु। प्रवृत्तिः भवति, परन्तु तत् स्थाने एव सार्वधातुकं सार्वधातुक आर्धधातुकयोः इदानीं वयं दृष्टवन्तः गुणः भवति इति, परन्तु सार्वधातुकम् अपित् इति अस्ति। अत्र प्रसक्तिः भवति, प्रवृत्तिः भवति, परन्तु अत्र निषेधकार्यं भवति खलु। यत्र प्रवृत्तिः भवति तत्रैव निषेधः अपि भवति, मनसि स्थापयतु। इदानीम् अत्र सार्वधातुकम् अपित् अस्ति, अपित् अस्ति चेत् नित् आरोपितं भवति, नित्वत् भवति, अतः निति च इति सूत्रेण गुणनिषेधः भवति। इदानीम् अत्र अधिकारसूत्रं भवति। अधिकारसूत्रम् अनुवृत्तिरूपेण एव अग्रे अग्रे आयाति। इदानीम् अत्र पश्येम, एतत् अनुवृत्तिसहितसूत्रम् इत्युक्ते किम्? इदानीं पश्यतु, अनुवृत्तिसहितसूत्रम् एचः अचि ऐ औ आय् आवः इति अस्ति। इदानीं पश्यतु, एचः ऐ औ आय् आव् इति अस्ति खलु। अत्र अनुवृत्तिसहितसूत्रमपि अस्ति, अचि इति अस्ति, अग्रे आयाति खलु अचि इति। एतत् अनुवृत्तिसहितसूत्रम्। अच्वर्णः परे अस्ति चेदेव एतत् एचो एव यवः कार्यं करोति इति। अनुवृत्तिसहितसूत्रं सर्वदा आयाति एव। अस्तु, मृण्णालिनी मङ्गलश्लोकं वदतु। येनाक्षरां सहनाववतु। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु। तेजस्विनावधीतमस्तु अग्रे भगिनी न स्मरन्। सहनाववतु सहनौ भुनक्तु। भवती जानाति वा वीणा भगिनी? सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ सर्वेभ्यः नमस्कारः। अत्र किञ्चित् प्रश्नः उदेति चेत् लिखतु, अन्तिम अग्रिमवर्गे एतत् विषये पृच्छतु। धन्यवादः। धन्यवादः महोदय, धन्यवादः।